The emotionally charged vow of accepting a Sishya wholeheartedly and giving the Sishya everything of one's learning, मम व्रते मम व्रते हृदयन्ते दधामि. followed by the Sannyasa Diksha with the Omkara Pranava mantra and the Mahavakyas being given to the Sishya. After this, Jagadguru gave an Anugraha Bhashanam in 4 languages, proclaiming his Sishya Satya Chandrasekharendra Saraswati Shankaracharya Swami. Satya for Kanchipuram, Satyavrata Namankita Kanchi Divya Kshetre. Satya for the Satyanarayana Kshetram of Annavaram from which the young Acharya comes. And Satya because his previous name began with the word Satya. And in an interesting pun of the numeric value of Aksharas, Satya has the numbers 7 and 1, and the young Acharya is the 71st Acharya of the great Sri Kanchi Kamakoti Peetham. गुरु ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परम ब्रह्म तस्मै श्री गुरवे नमः. नारायणं पद्मभुवं वसिष्ठं शक्तिं च तत्पुत्र पराशरं च व्यासं शुकं गौडपदं महान्तं गोविन्द योगीन्द्रमथास्य शिष्यं श्री शंकराचार्यम् अथास्य पद्मपादं च हस्तामलकं च शिष्यं तन्तोटकं वार्तिककारमन्यान् अस्मद्गुरून् सन्ततमानतोऽस्मि. श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पाद शंकरं लोकशंकरम्. अपार करुणासिन्धुं ज्ञानदं शान्तरूपिणं श्री चंद्रशेखरगुरुं प्रणमामि मुदान्वहम्. देवे देहे च देशे च भक्त्यारोग्य सुखप्रदं बुध पामर सेव्यन्तं श्री जयेन्द्रं नमाम्यहम्. सदाशिव समारंभां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वंदे गुरु परंपराम्. श्रीचरणानाम् अनुग्रहेण गुरु परंपरा अनुग्रहेण च एतत् तुरीयाश्रम स्वीकरण कार्यक्रमः सम्यक् सम्पन्नः. सनातन धर्म संरक्षणार्थम अद्वैत तत्व सिद्धांतस्य प्रचारार्थम ब्रह्म सत्यम जगन्मिथ्या जीवो ब्रह्मैव नापरः इति औपनिषद तत्वस्य मतस्य प्रचारार्थम कांच्यां प्रतिष्ठापितस्य कांची कामकोटिपीठस्य या गुरुपरंपरा अनुवर्तते तस्यां गुरुपरंपरायां अस्मत् परमगुरवः तथा गुरवश्च ये श्री श्री चंद्रशेखरेन्द्र सरस्वती शंकराचार्याः तथा अस्माकं गुरवः ये श्री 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 जयेन्द्र सरस्वती शंकराचार्याः एते सर्वेपि लोकोद्धारणार्थं लोकस्य उपकारार्थं धर्मस्य संरक्षणार्थं श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करमिति अभिप्रायस्य कार्यरूपेण निर्वहणार्थम् अनेक शुकस्य गीतं श्रूयते. अनेक धार्मिक सामाजिक कार्याणि कृत्वा अस्माकम् इदानीमपि अन्य रूपेण अनुग्रहं वितरन्तो वर्तन्ते. तेषाम् अनुग्रहबलेन यः अद्य कार्यक्रमः सम्पन्नः तस्य वैदिकाङ्गत्वेन योगपट्टसहित नामस्य उद्घोषणमपि अङ्गभूतमिति मत्वा इदानीं या परंपरा अनुवर्तते शंकर भगवत्पादतः आरभ्य सुरेश्वराचार्याः सर्वज्ञात्म सरस्वती स्वामिपादाः इति ततः प्रभृति या परंपरा अस्माकं
चंद्रशेखरे सरस्वती स्वामिपादाः जयेन्द्र सरस्वती स्वामिपादाः इति या परंपरा अनुवर्तते तस्यां परंपरायाम् अद्य अस्माकं सौभाग्यवशेन तेषाम् अनुग्रहबलेन तेषामेव अनुग्रहबलेनैव एतत् कार्यं सुसम्पन्नमिति धिया नामरूपे व्याकरवाणी इति विद्यते नामकरणम् इति धिया सत्य चंद्रशेखरेन्द्र सरस्वती सत्य चंद्रशेखरेन्द्र सरस्वती सकलवाद्यं सत्य चंद्रशेखरेन्द्र सरस्वती इति नाम्ना एतान् सर्वेपि भक्ताः स्तुवन्तः नमन्तः ध्यायन् स्तुवन् नमस्यंश्च यजमानस्तमेव च अनादिनिधनं ब्रह्मस्वरूपाः इति कृत्वा तद्विषये एतादृश नाम्ना सहित गुरुपरम्परां सर्वेपि भक्ताः ध्यात्वा गुरु अनुग्रहेण गुरोरनुग्रहादेव पुमान् पूर्णः प्रजायते प्रशान्तये अद्वैतवासना आविर्भवति नान्यथा इति उक्तं प्रणमत हृदितान् नित्यमाचार्यपादान् इति आचार्यपरम्परां सर्वेपि स्तुवन्तु तदनुग्रहेण सर्वेषां श्रेयः परम्परा अनुग्रहेण श्रेयः परम्पराः सर्वेपि अवाप्नुवन्ति इति चन्द्रमौळीश्वरं मत्वा सर्वेषां कृते आशीः प्रदीयते। नारायण हर हर शंकर हर हर शंकर। आदिशंकराचार्य परंपरागत मूलाम्नाय सर्वज्ञ श्री कांचिकामकोटिपीठाधिपति जगद्गुरु शंकर विजयेन्द्र सरस्वती महाराज की। आदिशंकराचार्य परंपरागत मूलाम्नाय सर्वज्ञ श्री कांचिकामकोटिपीठाधिपति जगद्गुरु श्री सत्य चंद्रशेखरेन्द्र सरस्वती महाराज की। श्री सत्य चंद्रशेखरेन्द्र सरस्वती महाराज की। श्री सत्य चंद्रशेखरेन्द्र सरस्वती महाराज की।